ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं नवमं दशकं जगत्सृष्टिवर्णनम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् ततीक्ष्ण कुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजां स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। महार्णव विघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् कयेष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् कयेष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान्
न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही ततः स सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमाधते भवदनुग्रहैकाग्रही शतेन परिवत्सरैः दृढसमाधि बन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपम् अन्तर्दृशा यचष्ट परितुष्टदीः भुजगभोग भागाश्रयम् शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपम् अन्तर्दृशा यचष्ट परितुष्टधीः भुजगभोगभागाश्रयम्। ధన్యవాదः. రామ్ రామ్.